सहोदरस्य नाम कृष्णः। जनकः कृष्णः। जनकस्य नाम कृष्णः। उत्तमं। बालकः बालकस्य। जनकः जनकस्य। बालिका बालिकायाः। बालिका सीता बालिकायाः नाम सीता। बालिकायाः नाम सीता। बालिका बालिकायाः। महिला महिलायाः मापिका मापिकायाः स्थालिका स्थालिकायाः गायिका गायिकायाः गायिका गायिकायाः छात्रा छात्रायाः अध्यापिका अध्यापिकायाः अध्यापिका सीता। वाक्यम् अध्यापिकायाः नाम सीता। गायिका लता गायिकायाः नाम लता। छात्रा सोनाली छात्रायाः नाम सोनाली। वैद्या ईश्वरी वैद्यायाः नाम ईश्वरी। महिला दादिका महिलायाः नाम दादिका। बालिका बालिकायाः महिला महिलायाः जननी सीता जनन्याः नाम सीता जननी जनन्याः लेखनी लेखन्याः अंकनी अंकन्याः पुत्री पुत्र्याः सहोदरी सहोदर्याः नर्तकी नर्तक्याः चित्रकारी चित्रकार्याः चित्रकारी ईशा चित्रकार्याः नाम ईशा नर्तकी ईशा नर्तक्याः नाम ईशा सहोदरी ईशा सहोदर्याः नाम ईशा पुत्री ईशा पुत्र्याः नाम ईशा जननी ईश्वरी जनन्याः नाम ईश्वरी सहोदरी सोनाली सहोदर्याः नाम सोनाली। सम्यक्। बालकः बालकस्य बालिका बालिकायाः जननी जनन्याः पुस्तकं पुस्तकं पुस्तकस्य पुस्तकं रामायणं पुस्तकस्य नाम रामायणं पुस्तकं पुस्तकस्य फलं पुष्पं वनं गृहं मन्दिरं सम्यक्। फलं कदलीफलं फलस्य फलं सेवफलं फलं फलं न फलं फलं आम्रफलं फलस्य फलस्य नाम आम्रफलं पुष्पं पाटलपुष्पं पुष्पं पारिजातं पुष्पं कमलं पुष्पस्य नाम कमलं मन्दिरं सोमनाथ मन्दिरं सोमनाथ मन्दिरं सम्यक्। नगरं मुम्बै नगरं नगरस्य नाम मुम्बै नगरं सम्यक्। पुष्पं पुष्पस्य फलं फलस्य बालकः बालकस्य
पुस्तकं पुस्तकस्य पुस्तकस्य बालिका बालिका बालिकायाः उत्तमं जननी जनन्याः जनन्याः सम्यक् जननी जनन्याः न्याः। वाक्यं वदामः वा एकः एकः वदतु जयकुमार महोदय फलम् आम्रफलं फलस्य नाम आम्रफलम् बालककृष्ण बालकस्य नाम कृष्ण उत्तमं बालिका राधा बालिका राधा बालक्याः नाम राधा पुनः बालिका राधा बालिकायाः नाम राधा उत्तमं सम्यक् जननी राधा जननी राधा जनन्याः नाम राधा उत्तमं सम्यक् मम जनकस्य नाम मम जनन्याः नाम एवं वदति वा मम कार्यालयस्य नाम मम विद्यालयस्य नाम मम जनकस्य नाम कृष्ण कृष्णस्य ज्येष्ठा नाम बलराम कृष्णस्य ज्येष्ठस्य नाम बलरामः कृष्णस्य ज्येष्ठस्य नाम बलरामः नाम सम्यक् नाम बलरामः सीतास्य पतिः रामः बालिका बालिकायाः सीतायाः पतिः रामः उत्तमम् अनन्तरं महोदय बालिका नाम ईश्वरी सो वाक्यं बालिकाः याः महिलायाः बालिकाः नाम महिलायाः बालिकायाः नाम ईश्वरी कार्यालय नाम यूटिका नेशनल कार्यालयस्य नाम यूटिका नेशनल उत्तमम् ईश्वरी भगिनी मम जनकस्य नाम केदार मम जनन्याः नाम पद्मा मम पुस्तकस्य नाम गीता उत्तमं सम्यक् केदारः मम जनकस्य नाम केदारः सम्यक् रञ्जनी भगिनी पुस्तकस्य नाम रामायणं मन्दिरस्य नाम केदारेश्वर मन्दिरं कार्यालयः नाम HP वाक्यं कार्यालयः HP वाक्यं किं भवति बालकः बालकस्य कार्यालयः कार्यालयस्य मम कार्यालयस्य नाम HP सम्यक् वेङ्कट महोदय बालकः नामस्य शान्ति बालकः नामस्य वेङ्कट बालकः वेङ्कटः बालकस्य नाम वेङ्कटः सम्यक् बालकस्य नाम वेङ्कटः ओके कार्यालयस्य नामक बोन्नाडा कार्यालयस्य नाम बोन्नाडा सम्यक् उत्तमम् अनीश महोदय पुत्रः नमन मम पुत्रस्य नाम नमन पुत्री नमामि मम पुत्र्याः नाम नमामि जननी ब्रह्मदेवी मम जनन्याः नाम ब्रह्मदेवी उत्तमं सम्यक् सोनाली भगिनी मम जनकस्य नाम रवीन्द्र मम जनन्यायाः नाम जयश्री फलस्य नाम सीताफल उत्तमं सम्यक् राघवेन्द्र
गायकस्य नाम रामः। बालिकाया नाम सीता। छात्रायाः नाम माधुरी। उत्तमं, सम्यक्। दानिका भगिनी। मम पुत्र्याः नाम तनिष्का। मम कार्यानस्य नाम पुङ्गा। मम जनकस्य नाम सेन्। मम जनन्याः नाम यामिनिका। उत्तमं, सम्यक्। ऋषभवाणीदास महोदय। मम जनन्यः नाम सत्यवती। मम गृहस्य नाम इस्कॉन। सम्यक्। ईशा। वसुदेवस्य पत्नी देवकी। पत्नी, वसुदेवस्य पत्नी देवकी। सम्यक्। देवक्याः पति वसुदेवस्य पुत्रः कृष्णः। कृष्णस्य ज्येष्ठः बलरामः। उत्तमं। मौलिका। मम कार्यालयस्य नाम टोयोटा। मम जननस्य नाम रश्मि। लेखनी लेखन्याः जननी। मम जनन्यस्य नाम रश्मि। पुनः लेखनी लेखन्याः जननी। जनन्याः। मम जनन्याः नाम। मम जनन्याः नाम रश्मि। मम धर्मस्य नाम इस्कॉन। उत्तमं, सम्यक्। बालकः बालकस्य, पुस्तकं पुस्तकस्य, बालिका बालिकायाः, जननी जनन्याः। अग्रे। लेखनी अस्ति, हस्तः अस्ति। लेखनी हस्ते अस्ति। लेखनी कुत्र अस्ति? लेखनी हस्ते अस्ति। हस्तः हस्ते। बालकः विद्यालयः। बालकः विद्यालये अस्ति। जनकः कार्यालयः। अन्म्यूट् कुर्मः, वदामः। जनकः कार्यालयः। जनकः कार्यालये अस्ति। जनकः आपणः। जनकः अस्ति। जननी मन्दिरम्। जननी मन्दिरे अस्ति। जननी गृहम्। पुस्तकं स्यूतः। अस्ति। पुस्तकं हस्तः। पुस्तकं हस्ते अस्ति। पुस्तकं पुस्तकालयः। पुस्तकं पुस्तकालये अस्ति। धनं वित्तकोशः। जनकः मन्दिरम्। सिंहः वनम्। वानरः वनम्। सम्यक्। बालकः बालके। पुस्तकं पुस्तके। बालिका बालिकायां। जनकः वाटिका। जनकः वाटिकायाम् अस्ति। वस्त्रं कपाटिका। कपाटिकायाम् अस्ति। आभरणं कपाटिका। धनं कपाटिका। धनं कपाटिकायाम् अस्ति। धनं कपाटिकायाम् अस्ति। लेखनी पेटिका। उपनेत्रं पेटिका। पेटिकायाम् अस्ति। पुस्तकम् उत्पीठिका। स्थालिका उत्पीठिका। उपनेत्रम् उत्पीठिका। चषकः उत्पीठिका।
चषकः वाटिकायाम् अस्ति। वाटिकायाम् अस्ति। वृक्षः वाटिका। वृक्षः वाटिकायाम् अस्ति। पुष्पं वाटिका। वाटिकायाम् अस्ति। सम्यक्। बालिका बालिकायाम्। जननी जनन्याम्। नौका नदी। नौका नद्याम् अस्ति। मीनः नदी। मीनः नद्याम् अस्ति। जनकः काशी। जनकः काश्याम् अस्ति। जलं द्रोणी। द्रोण्याम् अस्ति। पायसं दर्वी। पायसं द्रव्याम् अस्ति। जनकः देहली। जनकः देहल्याम् अस्ति। बालकः नदी। बालकः नद्याम् अस्ति। जलं कूपी। जलं कूप्याम् अस्ति। जलं कूप्याम् अस्ति। बालकः बालके। पुस्तकं पुस्तके। बालिका बालिकायां। सम्यक्। जननी जनन्याम्। जनन्या सम्यक्। एकैकः वाक्यं वदामः। श्रीरञ्जिनी भगिनी। जलं कूप्याम् अस्ति। फलं वने वने अस्ति। अस्ति। भोजनं स्थालिकायाम् अस्ति। सम्यक्। उत्तमम्। ईशा भगिनी। पुष्पं वृक्षे अस्ति। फलं वृक्षे अस्ति। धनं पेटिकायाम् अस्ति। फलं स्थालिकायाम् अस्ति। सम्यक्। राघवेन्द्र महोदय। जननी मंदिरे अस्ति। जननी गृहे अस्ति। लेखनी कपाटिकायाम् अस्ति। सम्यक्। सोनाली भगिनी। लेखनी हस्ते अस्ति। फलं वृक्षेयाम् अस्ति। बालकः बालके। बालिका बालिकायां। बालकः बालके। वृक्षः वृक्षिकायाम्। बालकः बालके। चषकः चषके। वृक्षः वृक्षे। फलं वृक्षे अस्ति। धनं पेटिकायाम् अस्ति। सम्यक्। धनिका भगिनी। जलं नद्याम् अस्ति। जलं कूप्याम् अस्ति। जलं द्रोण्याम् अस्ति। सम्यक्। जलं द्रोण्याम् अस्ति। अनिशा। जननी ग्रामे अस्ति। भार्या नगरे अस्ति। फलं वृक्षे अस्ति। लेखनी उत्पीठिकायाम् अस्ति। सम्यक्। ग्रामः ग्रामे। उत्तमं। मौलिक वदतु। भोजनं स्थालिकायाम् अस्ति। दूरवाणी पेटिकायाम् अस्ति। जलः कूप्याम् अस्ति। जलं कूप्याम् अस्ति। सम्यक्। अनन्त महोदय। कंप्यूटर उत्पीठिका टेबल को क्या बोलते हैं? उत्पीठिकायाम् अस्ति। सङ्गणकम् उत्पीठिकायाम् अस्ति। सम्यक्। फलं वृक्षायाम् अस्ति। बालकः बालके। वृक्षः वृक्षे। फलं वृक्षे अस्ति। फलं वृक्षे अस्ति। सम्यक्। ईश्वरी भगिनी। सिंहः वने अस्ति। जलं नद्याम् अस्ति। दूरवाणी कपाटिकायाम् अस्ति। सम्यक्। अरविन्द महोदय। मीनः नद्याम् अस्ति। वानरः वृक्षे अस्ति। वस्तु पेटिकायाम् अस्ति। मषी लेखन्याम् अस्ति। सम्यक्।
ऋषभवाणीदास महोदय। फलं वृक्षे अस्ति, पुष्पं वाटिकायाम् अस्ति, मीनः नद्याम् अस्ति। सम्यक्। सर्वे उक्तवन्तः वा? वेङ्कट महोदय उक्तवान् वा? अनीश महोदय, वेङ्कट महोदय। जलं कूप्यम् अस्ति, फलं वृक्षे अस्ति, जलं वापे अस्ति, वाप्याम् अस्ति, पुस्तकं स्तूते अस्ति। सम्यक्। अनीश महोदय अस्ति वा? अनीश महोदय। पुस्तकम् उत्पीठिकायाम् अस्ति, सिंहं वने अस्ति, जलं कूप्याः अस्ति। कूप्याम् अस्ति। सम्यक्। जनकः कुत्र अस्ति? जनकः विद्यालये अस्ति, जनकः कार्यालये अस्ति, जनकः आपणे अस्ति, जनकः वित्तकोशे अस्ति, जनकः देहल्याम् अस्ति, जनकः काश्याम् अस्ति, जनकः वाटिकायाम् अस्ति। पुस्तकं कुत्र अस्ति? पुस्तकं स्यूते अस्ति, पुस्तकं हस्ते अस्ति, पुस्तकम् आपणे अस्ति। एवं कुत्र? एकं प्रश्नवाक्यम्, अनेकानि उत्तरवाक्यानि वयं वक्तुं शक्नुमः। अस्तु, स्पष्टम् एतावत्पर्यन्तं? बालकः बालकस्य, पुस्तकं पुस्तकस्य, बालिका बालिकायाः, जननी जनन्याः। अनन्तरं बालकः बालके, पुस्तकं पुस्तके, बालिका बालिकायां, जननी जनन्याम्। स्पष्टम्? अग्रे गच्छामः। किमस्ति? चषकः, चषकः, चषकाः। पठितवन्तः, स्मरन्ति किल? चषकः, चषकाः। चमसः, चमसः, बालकः, बालकाः। छात्रः, सम्यक्, उत्तमम्। चषकः अस्ति, चषकद्वयम् अस्ति, चषकः अस्ति, चषकद्वयम् अस्ति, चषकद्वयम्, चषकत्रयम् अस्ति, चषकत्रयम् अस्ति, अस्ति, अस्ति। चषकचतुष्टयम् अस्ति, चषकः चतुष्टयं न, चषकचतुष्टयं समस्तपदं भवति, एकं पदं भवति। चषकः अस्ति, पुनः चषकद्वयम् अस्ति, चषकत्रयम् अस्ति, चषकः त्रयं न, चषकत्रयम्, चषकचतुष्टयम् अस्ति, पञ्चचषकाः सन्ति, पुनः चषकः अस्ति, चषकद्वयम् अस्ति, चषकत्रयम् अस्ति, चषकचतुष्टयम् अस्ति, पञ्चचषकाः सन्ति, षट्चषकाः सन्ति, सप्त अष्ट नव दश सन्ति सन्ति सन्ति। अस्तु, चमसः अस्ति, चमसद्वयम् अस्ति, चमसत्रयम् अस्ति,
चमसत्रयम् अस्ति त्रयम् अस्ति त्रयम् चमसचतुष्टयम् अस्ति चतुष्टयम् अस्ति पञ्चचमसाः सन्ति पञ्चचमसाः सन्ति पुनः चमसः अस्ति चमसचतुष्टयम् चमसः चतुष्टयम् न चमसचतुष्टयम् पञ्चचमसः सन्ति पञ्चचमसाः सन्ति बालकः अस्ति पुनः एकवारं वदामि सम्यक् शृण्वन्तु एकवारम् अहं वदामि बालकः अस्ति एकनिमिषं महोदय बालकः अस्ति बालकद्वयम् अस्ति बालकत्रयम् अस्ति बालकचतुष्टयम् अस्ति पञ्चबालकाः सन्ति चमसः अस्ति उत्तमं सम्यक् एकैकः वदतु अनीश पाण्डे महोदय वदतु चषकः अस्ति चषकद्वयम् अस्ति चषकत्रयम् अस्ति चषकचतुष्टयम् अस्ति पञ्चचषकाः सन्ति सम्यक् ऋषभमणिदास महोदय बालकः अस्ति बालकद्वयमस्ति बालकत्रयमस्ति बालकचतुष्टयमस्ति पञ्च बालकाः सन्ति सम्यक् ईशा भगिनी पुत्रः अस्ति पुत्रद्वयम् अस्ति पुत्रत्रयम् अस्ति पुत्रचतुष्टयम् अस्ति पञ्चपुत्राः सन्ति उत्तमं छात्रः अस्ति छात्रद्वयम् अस्ति छात्रत्रयम् अस्ति छात्रचतुष्टयम् अस्ति पञ्च छात्राः सन्ति उत्तमं छात्रचतुष्टयम् अस्ति पञ्च छात्राः सन्ति द्वयं त्रयं चतुष्टयं सम्यक् चषकः अस्ति चषकद्वयम् अस्ति चषकद्वयम् चषकत्रयम् अस्ति चषकचतुष्टयम् अस्ति पञ्च चषकाः सन्ति उत्तमं श्रीरञ्जनी भगिनी चमसः अस्ति चमसद्वयम् अस्ति चमसद्वयम् अस्ति चमसत्रयम् अस्ति चतुष्टयम् अस्ति पञ्च चमसः सन्ति पञ्च चमसाः सन्ति उत्तमं सम्यक् मौलिक बालकः अस्ति एकं बालकः अस्ति द्वे बालकः अस्ति बालकः अस्ति सम्यक् शृणोतु ईश्वरी भगिनी छात्रः अस्ति छात्रद्वयम् अस्ति छात्रत्रयम् अस्ति छात्रचतुष्टयम् अस्ति पञ्च छात्राः सन्ति उत्तमं
अनन्तमहोदय बालकः अस्ति। बालक अस्ति, बालकद्वयम् अस्ति, बालकत्रयम् अस्ति, चतुर्षः अस्ति, चतुष्टयम् अस्ति, and पञ्च बालकाः सन्ति। वेङ्कटमहोदय चमसः अस्ति। चमसः अस्ति, द्वयं चमसः अस्ति। एकवारं वदामि, सम्यक् शृणोतु। बालकः अस्ति, बालकद्वयम् अस्ति, बालकत्रयम् अस्ति, बालकचतुष्टयम् अस्ति, पञ्चबालकाः सन्ति। वदतु। बालकः अस्ति, बालकः अस्ति, बालकः द्वयम् अस्ति, बालकद्वयम् अस्ति, बालकत्रयम् अस्ति, चतुष्टयम् अस्ति, बालक पञ्चबालकाः सन्ति। सम्यक्। राघवेन्द्र महोदय स्यूतः अस्ति। स्यूतः अस्ति, स्यूतः द्वयम् अस्ति, स्यूतः त्रयम् अस्ति, स्यूतः चतुष्टयम् अस्ति, पञ्चस्यूताः सन्ति। पञ्चस्यूताः सन्ति। उत्तमं। दण्डः अस्ति। दण्डः अस्ति, दण्डद्वयम् अस्ति, दण्डत्रयम् अस्ति, दण्डचतुष्टयम् अस्ति, पञ्चदण्डायां सन्ति। बालकः बालकाः, दण्डः दण्डाः। सम्यक्। चषकः अस्ति। सोनाली भगिनी। चषकः अस्ति, चषकद्वयम् अस्ति, चषकत्रयम् अस्ति, चषकचतुष्टयम् अस्ति, चतुष्टयम् अस्ति, पञ्च चषकाः सन्ति। उत्तमं। सम्यक्। अनुबन्धचतुष्टयं श्रुतवन्तः वा? अनुबन्धचतुष्टयं, चतुष्टयं, द्वयं, त्रयं, चतुष्टयं। मौलिक वदतु। कार्यानं मास्तु। चषकः अस्ति, द्वयं चषकः। सम्यक् शृणोतु, चिन्ता नास्ति। बालकः अस्ति, बालकद्वयम् अस्ति, बालकत्रयम् अस्ति, बालकचतुष्टयम् अस्ति, पञ्चबालकाः सन्ति। चषकः अस्ति, चषकद्वयम् अस्ति, चषकत्रयम् अस्ति, चषकचतुष्टयम् अस्ति, पञ्चचषकाः सन्ति। सम्यक्। पुस्तकम् अस्ति, पुस्तकद्वयम् अस्ति, पुस्तकत्रयम् अस्ति, पुस्तकचतुष्टयम् अस्ति, पञ्चपुस्तकानि सन्ति। पुस्तकं पुस्तकानि, फलं फलानि, पुष्पं पुष्पाणि, वनं वनानि। सम्यक्। उत्तमं। पुस्तकद्वयम् अस्ति, पुस्तकद्वयम् अस्ति, पुस्तकत्रयम् अस्ति, पुस्तकचतुष्टयम् अस्ति, पञ्चपुस्तकानि सन्ति। सम्यक्। फलम् अस्ति, फलचतुष्टयम् अस्ति, पञ्चफलानि सन्ति। उत्तमं। मन्दिरम् अस्ति, मन्दिरद्वयम् अस्ति, मन्दिरत्रयम् अस्ति, मन्दिरचतुष्टयम् अस्ति, पञ्चमन्दिराणि सन्ति। पुष्पम् अस्ति, पुष्पद्वयम् अस्ति, पुष्पचतुष्टयम् अस्ति, पञ्चपुष्पाणि सन्ति। उत्तमं। पुष्पम् अस्ति, पुष्पद्वयम् अस्ति, पुष्पत्रयम् अस्ति,
पुष्पचतुष्टयम् अस्ति, पञ्चपुष्पाणि सन्ति। सम्यक्। विमानम् अस्ति, विमानम् अस्ति, विमानद्वयमस्ति, विमानत्रयमस्ति, विमानचतुष्टयमस्ति, पञ्चविमानानि सन्ति। यानम् अस्ति, यानमस्ति, यानद्वयमस्ति, यानत्रयमस्ति, यानचतुष्टयमस्ति, पञ्चयानानि सन्ति। कार्यानम् अस्ति, कार्यानमस्ति, कार्यानद्वयमस्ति, कार्यानत्रयमस्ति, कार्यानचतुष्टयमस्ति, पञ्चकार्यानि सन्ति। पञ्चकार्यानानि सन्ति। पुस्तकं पुस्तकानि, वनं वनानि, गृहं गृहाणि। अग्रे गच्छामः। बालिका, बालिका अस्ति, बालिकाद्वयम् अस्ति। वदतु। बालिकात्रयमस्ति, बालिकायाः पञ्चबालिकाः सन्ति। बालिका बालिकाः। मापिका मापिका मापिकायाः न, मापिकायाः नाम नवनीत। मापिका मापिकाः। बालिका बालिकायाः। हाँ, बालिकायाः नाम धनिका। बालिका अस्ति, बालिकाः सन्ति। बालिका बालिकाः। बालिकाः। उत्तमं। महिला, महिलायाः न, महिलाः। गायिका, छात्रा, उत्तमं। छात्रा अस्ति, छात्रद्वयमस्ति, चतुष्टयमस्ति, पञ्चछात्राः सन्ति। बालिका अस्ति, बालिका अस्ति, बालिकाद्वयमस्ति, बालिकात्रयमस्ति, बालिकाचतुष्टयमस्ति, पञ्चबालिकाः सन्ति। उत्तमं। मापिका अस्ति, मापिकाद्वयमस्ति, मापिकात्रयमस्ति, मापिकाचतुष्टयमस्ति, मापिकाः सन्ति। उत्तमं। जननी जनन्यः। लेखनी लेखन्यः। अंकनी अंकन्यः। कूपी कूप्यः। घटी घट्यः। नटी नटी नट्यः। नर्तकी नर्तक्याः न, नर्तक्याः नाम ईश्वरी। नर्तक्याः न, नर्तकी नर्तक्यः। लेखनी अस्ति, लेखनी द्वयम् अस्ति, लेखनी चतुष्टयमस्ति, पञ्चलेखन्यः सन्ति। लेखन्यः अस्ति। पञ्चलेखन्यः सन्ति। अंकनी अस्ति, अंकनी अस्ति, अंकनी द्वयमस्ति, अंकनी चतुष्टयमस्ति, पञ्च अंकन्याः सन्ति।
पञ्च अङ्कन्यः अङ्कन्यः सन्ति घटी अस्ति घटी अस्ति, द्वयमस्ति घटी त्रयमस्ति घटी चतुष्टयमस्ति पञ्चघट्यः सन्ति नदी अस्ति नदी द्वयमस्ति नदी त्रयमस्ति नद्यः सन्ति उत्तमं द्वयं त्रयं चतुष्टयम् सम्यक् द्वयं त्रयं चतुष्टयम् श्रीरञ्जिनी भगिनी वदतु एकं पदं स्वीकरोतु वदतु पञ्चपदानि वदतु पुस्तकम् अस्ति पुस्तकद्वयम् अस्ति पुस्तकत्रयम् अस्ति पुस्तकचतुष्टयम् अस्ति पञ्च पुस्तकाः सन्ति पुनः पञ्च पुस्तकानि सन्ति उत्तमम् ईशा भगिनी बालिका अस्ति बालिकाद्वयम् अस्ति बालिकात्रयम् अस्ति बालिकाचतुष्टयम् अस्ति पञ्च बालिकाः सन्ति आरभ्यन्तु महोदय लेखनी अस्ति लेखनी द्वयम् अस्ति लेखनी त्रयम् अस्ति लेखनी चतुष्टयम् अस्ति पञ्च लेखन्यः सन्ति पुनः पञ्च लेखन्यः सन्ति पञ्चलेखन्यः सन्ति वेङ्कटमहोदय अस्ति वा सोनाली भगिनी जननी अस्ति जननी द्वयम् अस्ति जननी त्रयम् अस्ति जननी चतुष्टयम् अस्ति चतुष्टयम् अस्ति पञ्च जनन्याः सन्ति पञ्च जनन्याः सन्ति एवं कर्तनं करोतु एकवारं जनन्यः जनन्यः जनन्याः न जनन्यः दानिका भगिनी पुष्पम् अस्ति पुष्पद्वयम् अस्ति पुष्पत्रयम् अस्ति पुष्पचतुष्टयम् अस्ति पञ्च पुष्पाणि सन्ति सम्यक् अनीश महोदय चमसः अस्ति चमसद्वयम् अस्ति चमसत्रयम् अस्ति चमसचतुष्टयम् अस्ति पञ्च चमसाः सन्ति अंकनी अस्ति अंकनी द्वयम् अस्ति अंकनी त्रयम् अस्ति अंकनी चतुष्टयम् अस्ति पञ्च अंकनाय सन्ति पञ्च अंकनाय सन्ति लेखनी लेखन्यः अंकनी अंकन्यः सन्ति पञ्च अंकन्यः सन्ति कूपी अस्ति कूपी द्वयम् अस्ति कूपी त्रयम् अस्ति कूपी चतुष्टयम् अस्ति पञ्च कूप्यः सन्ति उत्तमम् अनन्तरं महोदय चषकः अस्ति चषकद्वयम् अस्ति चषकत्रयम् अस्ति चषकत्रयं न चषकत्रयम् अस्ति चषकचतुष्टयम् अस्ति पञ्च चषकाः सन्ति उत्तमम् ईश्वरी भगिनी नदी अस्ति नदी द्वयम् अस्ति नदी त्रयम् अस्ति नदी चतुष्टयम् अस्ति पञ्च नद्यः सन्ति उत्तमं दीपिका भगिनी अस्ति वा मौलिका वदतु अस्तु बालकः अस्ति बालकद्वयम् अस्ति बालकत्रयम् अस्ति बालकचतुष्टयम् अस्ति पञ्च बालकाः सन्ति
एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त सप्त चमसाः सन्ति सप्त चमसाः सन्ति कति चमसाः सन्ति कति चमसाः सन्ति सप्त चषकाः सन्ति सप्त चमसाः सन्ति कति चमसाः सन्ति सप्त चमसाः सन्ति सप्त चमसाः सन्ति एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट अष्ट अङ्कन्यः सन्ति कति अङ्कन्यः सन्ति अष्ट अङ्कन्यः सन्ति अष्ट अङ्कन्यः सन्ति एकं द्वे त्रीणि चत्वारि पञ्च पञ्च लेखन्यः सन्ति पञ्च लेखन्यः सन्ति प्रश्नः कति कति एकं द्वे त्रीणि चत्वारि पञ्च षट् षट् चषकाः सन्ति कति चषकाः सन्ति प्रश्नः कति चषकाः सन्ति पञ्च लेखन्यः सन्ति कति लेखन्यः सन्ति अष्ट अङ्कन्यः सन्ति सप्त चमसाः सन्ति षट् चषकाः सन्ति हस्ते 10 अङ्गुल्यः सन्ति हस्ते कति अङ्गुल्यः सन्ति उत्तमं वर्गे 15 छात्राः सन्ति वर्गे कति छात्राः सन्ति वर्षे 12 मासाः सन्ति वर्षे वर्षे कति मासाः सन्ति कति स्यूते 5 पुस्तकानि सन्ति स्यूते कति पुस्तकानि सन्ति गृहे 5 जनाः सन्ति गृहे कति जनाः सन्ति मन्दिरे 10 भक्ताः सन्ति मन्दिरे कति भक्ताः सन्ति मन्दिरे कति भक्ताः सन्ति विद्यालये 15 छात्राः पठन्ति विद्यालये कति छात्राः पठन्ति सम्यक् गृहे 10 जनाः सन्ति गृहे कति जनाः सन्ति गृहे कति जनाः सन्ति उत्पीठिकायां 5 पुस्तकानि सन्ति उत्पीठिकायां कति पुस्तकानि सन्ति कपाटिकायां 5 पुस्तकानि सन्ति पेटिकायां 5 लेखन्यः सन्ति कति लेखन्यः सन्ति उत्तमम् अरविन्द महोदय 10 महिलाः सन्ति प्रश्नः कति महिलाः सन्ति उत्तमं सोनाली भगिनी 15 महिलाः सन्ति कति महिलाः सन्ति उत्तमं दानिका भगिनी 50 महिलाः सन्ति कति महिलाः सन्ति कति महिलाः सन्ति कति महिलाः सन्ति 5 महिलाः सन्ति कति महिलाः सन्ति
कति महिलाः सन्ति? ईशा भगिनी, महिलाद्वयम् अस्ति। महिलाः कति अस्ति? प्रश्नः, कति महिलाः सन्ति? कति महिलाः सन्ति? महिलात्रयम् अस्ति। कति महिलाः सन्ति? महिला चतुष्टयम् अस्ति। कति महिलाः सन्ति? उत्तमम्। 5 महिलाः सन्ति। कति महिलाः सन्ति? 100 महिलाः सन्ति। कति महिलाः सन्ति? एका महिला अस्ति। कति महिला अस्ति? प्रश्नः, कति महिलाः सन्ति? महिलाद्वयम् अस्ति। कति महिलाः सन्ति? महिलात्रयम् अस्ति। कति महिलाः सन्ति? उत्तमम्। गृहे 5 जनाः सन्ति। ईश्वरी भगिनी, कति गृहे पञ्च जनाः पुनः वदामि। गृहे 5 जनाः सन्ति। गृहे कति गृहे सन्ति? गृहे कति जनाः सन्ति? गृहे कति जनाः सन्ति? सम्यक्। स्यूते 5 पुस्तकानि सन्ति। स्यूते कति पुस्तकानि सन्ति? आपणे 5 फलानि सन्ति। आपणे कति फलानि सन्ति? उत्तमम्। अनन्त महोदय, विद्यालये 10 छात्राः सन्ति। विद्यालये कति छात्राः सन्ति? उत्तमम्। कति, सम्यक्। छात्रद्वयम् अस्ति। प्रश्नः, छात्राः कति अस्ति? कति छात्राः सन्ति? कति छात्राः सन्ति? कति छात्राः सन्ति? कति छात्राः सन्ति? छात्रत्रयम् अस्ति। कति छात्राः कति सन्ति? कति छात्राः सन्ति? छात्रद्वयम् अस्ति। प्रश्नः, कति छात्राः अस्ति? कति छात्राः अस्ति? सन्ति। कति सर्वदा सन्ति। कति सन्ति। छात्रत्रयम् अस्ति। कति छात्राः सन्ति? छात्रचतुष्टयम् अस्ति। कति छात्राः सन्ति? 5 छात्राः सन्ति। कति छात्राः सन्ति? सर्वदा सन्ति। कति सन्ति? अनीश पांडे महोदय, गृहे 5 जनाः सन्ति। गृहे कति जनाः सन्ति? दीपिका भगिनी, हस्ते 5 अङ्गुल्यः सन्ति। अस्ति वा दीपिका भगिनी? ऋषभवाणीदास महोदय, हस्ते 5 अङ्गुल्यः सन्ति। हस्ते कति अङ्गुल्यः सन्ति? सर्वे उक्तवन्तः वा? जयकुमार महोदय, स्यूते 5 पुस्तकानि सन्ति। स्यूते कति पुस्तकानि सन्ति? स्यूते पुस्तकद्वयम् अस्ति। स्यूते कति पुस्तकम् अस्ति? सन्ति। पुनः स्यूते कति पुस्तकं सन्ति? कति पुस्तकं सन्ति? फलानि पुस्तकानि सन्ति। गृहे स्यूते कति पुस्तकानि सन्ति? कति पुस्तकानि सन्ति? कति सर्वदा सन्ति। बालकः अस्ति। एकः बालकः अस्ति। चषकः अस्ति। एकः चषकः अस्ति। स्यूतः अस्ति। एकः स्यूतः अस्ति। बालिका अस्ति। एका बालिका अस्ति। महिला अस्ति। एका महिला अस्ति। जननी अस्ति। एका जननी अस्ति। लेखनी अस्ति। एका लेखनी अस्ति। पुस्तकम् अस्ति। एकं पुस्तकम् अस्ति।
फलम् अस्ति, एकं फलम् अस्ति। पुष्पम् अस्ति, एकं पुष्पम् अस्ति। एकः, एका, एकम्। बालकः अस्ति, एकः बालकः अस्ति, बालकद्वयम् अस्ति, बालकत्रयम् अस्ति, बालकचतुष्टयम् अस्ति, पञ्चबालकाः सन्ति। चषकः अस्ति, एकः चषकः अस्ति, चषकद्वयम् अस्ति, चषकत्रयम् अस्ति, चषकचतुष्टयम् अस्ति, पञ्चचषकाः सन्ति। कति चषकाः सन्ति? एकः चषकः अस्ति, चषकद्वयम् अस्ति, चषकत्रयम् अस्ति। कति बालिकाः सन्ति? एका बालिका अस्ति, बालिकाद्वयम् अस्ति, बालिकात्रयम् अस्ति, बालिकाचतुष्टयम् अस्ति, पञ्चबालिकाः सन्ति। कति जनन्यः सन्ति? एका जननी अस्ति, जननी द्वयम् अस्ति, जननी त्रयम् अस्ति, जननी चतुष्टयम् अस्ति, पञ्चजनन्यः सन्ति। कति पुस्तकानि सन्ति? एकं पुस्तकम् अस्ति, पुस्तकद्वयम् अस्ति, पुस्तकचतुष्टयम् अस्ति, एकं पुस्तकम् अस्ति, पुस्तकद्वयम् अस्ति, पुस्तकत्रयम् अस्ति, पुस्तकचतुष्टयम् अस्ति, पञ्चपुस्तकानि सन्ति। प्रश्नः, कति पुस्तकानि सन्ति? कति बालकाः सन्ति? कति बालिकाः सन्ति? कति जनकाः सन्ति? कति जनन्यः सन्ति? उत्तरम्, एका महिला अस्ति, महिलाद्वयम् अस्ति, महिलात्रयम् अस्ति, महिलाचतुष्टयम् अस्ति, पञ्चमहिलाः सन्ति। अस्तु, कोऽपि वाक्यं वक्तुमिच्छति चेत् एकवारं वदतु, अनन्तरं समापयामः। वाक्यं वदति वा? कति? प्रश्नः, उत्तरम्। ईश्वरी भगिनी, रञ्जनी भगिनी वदतु। एका बालिका अस्ति, बालिकाद्वयम् अस्ति, बालिकात्रयम् अस्ति, बालिकाचतुष्टयम् अस्ति, पञ्च बालिकानि सन्ति। महिलाः, बालिकाः सन्ति। उत्तमं। प्रश्नः, कति बालिकाः सन्ति? उत्तमं। कति बालिकाः सन्ति? एका बालिका अस्ति। उत्तमं, सम्यक्। ऋषभवाणीदास महोदय, प्रश्नः, उत्तरम्। वर्गे कति बालकाः सन्ति? वर्गे 5 बालकाः सन्ति। उत्तमं, सम्यक्। अन्य कोऽपि वक्तुमिच्छति वा? अरविन्दो महोदय। एकं फलम् अस्ति। प्रश्नः, प्रथमं प्रश्नः, अनन्तरम् उत्तरम्। कति फलं सन्ति? पुनः, कति फलानि सन्ति? कति फलानि सन्ति? एकं फलम् अस्ति, फलं द्वयम् अस्ति, फलं त्रयम् अस्ति। फलद्वयम् अस्ति, फलत्रयम् अस्ति, फलचतुष्टयम् अस्ति, पञ्च फलानि सन्ति। उत्तमम्। अस्तु, शान्तिमन्त्रम् उक्त्वा समापयामः, अनन्तरं भाषणं कुर्मः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। हरे कृष्ण।